नमो नमः कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीपरमात्मने नमः। अथ त्रयोदशोऽध्यायः। श्रीभगवानुवाच शरीरं कौन्तेय क्षेत्रमेत्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। क्षेत्रज्ञं चापि मां वेत्ति सर्वक्षेत्रेषु भारत। क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यदज्ञानमतं मम तच्क्षेत्रं यच्च यादृच्च यद्विकारि यदस्य स च यो यत्प्रभावश्च तत्समासेन मे शृणु। ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः। महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचराः। इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः। एतच्छेत्रं समासेन सविकारमुदाहृतम्। अमानित्वमतं भित्त्वा अहिंसा शान्तिराजवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः मनहङ्कार एव च दुःखदोषानुदर्शनम् असक्तिरनभिस्वाङ्गः पुत्रदारगृहादिषु नित्यं च समचित्तत्वम् निष्ठानिष्ठोपपत्तिषु मयि च अनन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वम् नरतिर्जनसंसदि अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम् एतत् ज्ञानमिति प्रोक्तम् अज्ञानं यदतोऽन्यथा ज्ञेयं यतः प्रवक्ष्यामि यज्ज्ञात्वा अनादिमत्परं ब्रह्म नासदुच्यते सर्वतः पाणिपादं तत् सर्वतः शिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृ च बहिरन्तश्च भूतानाम् आचरं चरमेव च सूक्ष्मत्वात् तदभिज्ञेयम् दूरस्थं चान्तिके च तत् पञ्चभूतेषु विभक्तमिव चास्थितम् भूतभर्तृज्ञेयम् कृष्णो प्रभविष्णु च ज्योतिषामपि तज्ज्योतिः तमसा परमुच्यते। ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्तये तदभिज्ञाय मद्भावायोपपद्यते। प्रकृतिं पुरुषं चैव विद्यनादेवभावपि विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान् कार्यकरणकर्तृत्वे हेतुः प्रकृतिरुच्यते। पुरुषा सुखदुःखानां भोक्तृत्वे हेतुरुच्यते। भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य शतसद्योनिजन्मसु उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः स एवं व्यक्ति पुरुषम् प्रकृतिं च गुणेशः सर्वदा वर्तमानोऽपि न स भूयो विजायते। ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन च परे अन्ये त्वैवमजानन्तः श्रुत्वान्येभ्य उपासते तेऽपि चातितरन्तेव कृत्यं कृतिपरायणाः यावत् सञ्जायते
गतिं प्रकृतेव च कर्माणि क्रियमाणानि सर्वदा या पश्यति तथात्मानं कर्तारं स पश्यति तदेव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वात् निबद्धत्वात्